नमो नमः विरूपेभ्यो विश्वरूपे विश्वभो नमो ॐ अम्बे अम्बिके अम्बालिके नमः नयति कचन स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति न सारिक्षो अरिषणेमहि स्वस्ति नो बृहस्पति ददातु पयः पृथिवीं पयो गदेशो पयो दिव्यन्तरिक्षे पयोदाः बृहस्पतिः प्रतिशः सन्तु वयम् विष्णोरराटमसे विष्णो शङ्करे विष्णो सौरसे विष्णो सममसे वैष्णवसे विष्णवे अग्रदेवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता आदित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पति देवतेन्द्रो देवता वरुणो देवता जौः शान्तिरन्तरिक्षगं शान्तिः पृथ्वी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः साम शान्तिरेधि सुशान्तिर्भवतु ॐ यतो यतः समीहसे ततो नो अभयम्